पञ्चनवतितमं दशकम् आदौ हैरण्यगर्भीं तनुमविकलजीवात्मिकामास्थितस्त्वं जीवत्वं प्राप्यमाया मायागुणगणखचितो वर्तसे विश्वयोने तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलम् भक्तिभावं गतेन छित्वा सत्त्वञ्च हित्वा पुनरनुपहितो वर्तिता त्वमेव, सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि दुर्निवार चित्तं तावद्गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोद्धुम् तुर्ये त्वय्येकभक्तिः शरणमिति भवान् हंसरूपेण न्यगादेत् सन्ति श्रेयांसि रुचिभिदया निर्मितानि क्षुद्रानन्दाश्च सन्त बहुविधगतयः कृष्णतेभ्यो भवेयुः त्वञ्चाचख्याथसख्ये ननु महिततमां श्रेयसां भक्तिमेकां त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा त्वद्भक्त्या तुष्टबुद्धे सुखमिह चरतो विच्युताशस्य चाशाः सर्वाः स्युःसौख्यमय्यः सलिलकुहरगस्येवतोैकमय्यः सोऽयं खल्विन्द्रलोकं कमलजभवनै योगसिद्धिश्च हृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रियाशान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजीयः सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरि दारुप्रपञ्चम् त्वद्भक्त्यो घे तथैव प्रदहति दुरितं दुर्मदः क्वेन्द्रियाणा चित्तार्द्रीभावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुद्ध्येत् कथं वा किमु बहु तपसा विद्यया वीतभक्तेः त्वद्गाथा स्वादसिद्धाञ्जनसततमरीमृज्यमानोऽयमात्मा चक्षुर्वत्तत्त्वसूक्ष्मम् भजति न तु तथाभ्यस्तया तर्ककोट्या ध्यानन्ते शीलयेयम् समतनुसुखबद्धासनो नासिकाग्रन्यस्ताक्षः पूरकाद्यैर्जितपवनपथश्चित्तपद्मं त्ववाञ्चम् ऊर्ध्वाग्रं भावयित्वा रविधुशिखिनः तत्रस्थं भावये त्वां स जलजलधरश्यामलं कोमलाङ्गम् आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहासस्यन्दार्द्रं कौस्तुभ श्रीपरिगतवनमालोरुहाराभिरामं श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलम् चारुस्निग्धोरुमम् भोरुहललितपदं भावयेऽहं भवन्तं सर्वाङ्गेष्वङ्गरङ्गत्कुतुकमतिमुखुर्धारयन्नीशचित्तं तत्राप्ये कत्र युञ्जे भदनसरसिजे सुन्दरे मन्दहासे तत्रालीनन्तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयम् मुहुरिति समुपारूढयोगो भवेयम् इत्थं त्वध्यानयोगे सति पुनरणिमद्यष्टसंसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहम् त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात् श्री हरे नमः